हरिः ओं नमः सर्वेभ्यः। भाषापाकः प्रथमः इत्यस्यद्य 15 पाठः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानं क्रियापदविचारः इति प्रकरणम् अधीयमानम् अस्ति। अस्य प्रकरणस्य प्रारम्भिकाः अध्यायाः अधीताः। अवशिष्टानाम् अध्यायानाम् अध्ययनं कृत्वा अद्य एव अस्य अध्ययनं समापयामः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 54तमः पाठः पिदधाति इति शब्दस्य विषये किञ्चित् विवृणोति। पिदधाति क्लोजेस् डाउन्, कवर्स्। अयं शब्दः सामान्यरूपेण भाषायां प्रयुक्तः दृश्यते। भाषायाः अध्ययनस्य प्रारम्भिकस्तरीयेषु वर्गेषु अपि द्वारं पिदधातु इति प्रयोगः पाठ्यते। तत्र वस्तुतः धा इति धातुः अस्ति, अपि इति उपसर्गः अस्ति। अपि प्लस धा इत्यस्य लट् लकारे अपि दधाति, just like the way da becomes dadati, dha becomes dadhati, so api dadhati तदनन्तरम् अकारस्य कथञ्चित् लोपः भवति, तत्र पि दधाति इति रूपं दृश्यते। तस्यैव विषये अत्र अग्रे विशेषाः उक्ताः वर्तन्ते। अव इति उपसर्गः तथा च अपि इति उपसर्गः इत्येतयोः द्वयोः उपसर्गयोः आदौ विद्यमानस्य अकारस्य प्रयोगे कुत्रचित् लोपः कृतः अस्ति। पाणिनिना अस्मिन् विषये किमपि सूत्रपाठे न उच्यते, परन्तु अत्र कश्चन अन्यः वैयाकरणः आसीत् भागुरिः इति। तस्य मतेन एतयोः उपसर्गयोः अकारस्य लोपः कृतः दृश्यते। अतः तत्र सिद्धान्तकौमुद्याम् अस्मिन् सन्दर्भे भागुरेः निर्देशं कृत्वा विवरणं दत्तमस्ति। वष्टि भागुरिः अल्लोपम् अवाप्योः उपसर्गयोः। वष्टि इत्युक्ते इच्छति, वशकान्तौ इति धातोः लट्लकारस्य रूपम्। अस becomes अस्ति, वश becomes वष्टि, शास becomes शास्ति। अनेन प्रकारेण तत्र लट्लकारस्य रूपाणि भवन्ति। वष्टि इत्युक्ते इच्छति। भागुरिः इति वैयाकरणस्य नाम वष्टि भागुरिः। किं वष्टि, किं सः इच्छति? अव अपि इत्येतयोः सन्धिं कृत्वा अवाप्योः उपसर्गयोः। भागुरिः इति वैयाकरणः अव तथा अपि इति उपसर्गयोः अकारस्य लोपम् इच्छति इति आशयः। अतः अपि प्लस दधाति इत्यत्र अपि दधाति सन्धि इति किमपि नास्ति, वर्णमेलनमपि नास्ति, केवलं तत्र अपि एंड दधाति कम टुगेदर, अपि दधाति तत्र अकारस्य लोपं कृत्वा पि दधाति इति रूपं सिद्ध्यति। अकारस्य लोपे कृते भागुरेः मतेन पि दधाति इति शब्दः साधुत्वं प्राप्नोति। एवमेव धा इत्यस्मात् धातोः अपि उपसर्गस्य उपस्थितौ ल्यप प्रत्ययः क्रियते। सो दिस रूल इज नॉट रेस्ट्रिक्टेड टू लट् लकार, सर्वत्र भवति। अपि प्लस धा प्लस ल्यप अपिधाय इत्यस्य स्थाने पिधाय इति भवति। एवमेव ल्युट् प्रत्यये कृते पिधान, well known word in the Jyotisha Shastra, astronomy, पिधान, when one planetary body covers say sun or another planetary body, we say there is a pidhana. Similarly, api plus dha plus t gives
पीहित। अनेन प्रकारेण अत्र अपि इति उपसर्गस्य अकारस्य लोपः कृतः दृश्यते। इदं भागुरेः मतम् अस्ति। अतः पाणिनिमतेन इत्युक्ते those who are strict followers of the Paninian grammar, for them there is no such rule in अष्टाध्यायी। अतः तेषां मतेन अपि दधाति इति अपि रूपं साधु। अतः अयम् अकारस्य लोपः नित्यं भवति इति नास्ति, कुत्रचित् प्रयोगे कृतः दृश्यते। तादृशाः प्रचलिताः शब्दाः सन्ति चेत् तत्र कथं स्पष्टीकरणं दातव्यम् इति चेत् भागुरिः इति वैयाकरणः अवाप्योः उपसर्गयोः अल्लोपम् अकारस्य लोपं वष्टि इच्छति इति आशयः। अतः अपि दधाति इत्यस्य अपि प्रयोगाः दृश्यन्ते। धनेनाधर्मलब्धेन यत् छिद्रम् अपि धीयते। वेरी ब्यूटिफुल श्लोक फ्रॉम विदुर नीति महाभारतम। धनेनाधर्मलब्धेन यत् छिद्रम् अपि धीयते असंवृतं तद्भवति ततोऽन्यद् अवदीर्यते। If you use the dhana obtained by bad or incorrect means and try to use it to cover up some problems, that problem will definitely get uncovered later on, but it will also bring in other problems along with it. So never use adharma labdha dhana, money obtained by incorrect or say corrupted means, to do any of your work. धनेनाधर्मलब्धेन यत् छिद्रम अपि धीयते, a lacuna that gets closed down will reopen in a bigger manner later on इति आशयः। अत्र अपि धीयते इत्यत्र अपि इति उपसर्गस्य अकारः अवश्यं श्रूयते। एवमेव ईशावास्योपनिषत् तत्र विद्यमानः अयं श्लोकः हिरण्मयेन पात्रेण सत्यस्य अपिहितं मुखम्, तत्रापि अकारः अवश्यं श्रूयते। एतत् सर्वम् अपि इत्यस्य उपसर्गस्य विषये। एवमेव अव इति उपसर्गस्य विषये अपि अस्ति। अव प्लस गाः प्लस ल्यप, तत्र अवगाह्य इत्यस्य स्थाने वगाह्य इति भवति। कुमारसम्भवे प्रथमः श्लोकः अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधि वगाह्य स्थितः पृथिव्या इव मानदण्डः। अवगाह्य इत्यस्य स्थाने वगाह्य इति दृश्यते। अनेन प्रकारेण कुत्रचित् प्रयोगेषु अकारस्य अव तथा अपि इत्येतयोः उपसर्गयोः अकारस्य लोपः कृतः दृश्यते। अंडरस्टैंड दिस वर्ड। अस्माभिः कर्तुं शक्यते इति न, कृतः दृश्यते। वी सी दैट पर्टिकुलर लोपा बीइंग डन देयर। तत्र वष्टिभागुरिः अल्लोपम् अवाप्योः उपसर्गयोः अनेन प्रकारेण अस्य समाधानं दीयते। एतत् सर्वम् अस्मिन् पाठे चर्चितमस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 54तमः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 55तमः 56तमः च पाठः। इत्येतयोः द्वयोः पाठयोः मिलित्वा अध्ययनं कुर्मः। एतयोः द्वयोः पाठयोः णिच् प्रत्ययस्य स्वार्थे प्रयोगः कथं भवति इत्यस्मिन् सन्दर्भे किञ्चित् स्पष्टीकृतं वर्तते। तत्र आदौ केचन विषयाः पीठिकारूपेण वक्तव्याः। तत्र णिच् इति प्रत्ययः दशमगणस्य धातुभ्यः अवश्यं भवति। चुर इत्यस्य चोरयति, गण इत्यस्य गणयति, कथ इत्यस्य कथयति। तत्र विद्यमानः णिच् इति प्रत्ययः स्वार्थे भवति। स्वार्थे इत्युक्ते मूलधातोः अर्थः, स्व अर्थः, तस्य अर्थस्य परिवर्तनं कुत्रापि न भवति। यद्यपि तत्र चुर प्लस णिच् इति क्रियते, तथापि चुर इत्यस्य धातुपाठे उक्तः यः अर्थः सः एव चुर प्लस णिच् इत्यस्य अर्थः।
अन्येषां गणानां ये धातवः सन्ति, प्रथमगणः, द्वितीयगणः, तृतीयगणः इत्येतेषां विषये तु णिच् इति प्रत्ययः स्वार्थे न प्रयुज्यते, अपि तु प्रेरणार्थे, प्रयोजकः अस्मिन् अर्थे प्रयुज्यते। इत्युक्ते तत्र पठ इति मूलधातोः यः अर्थः तस्य अर्थस्य परिवर्तनं भवति। पठ इस् टु रीड्, तत्र णिच् प्रत्यये कृते पाठयति इस् टु मेक् somebody रीड्। लिख इत्युक्ते टु रैट्, लेखयति इत्युक्ते टु मेक् somebody रैट्। अनेन प्रकारेण दशमगणस्य धातुभ्यः स्वार्थे णिच् प्रत्ययः, अन्यगणस्य धातूनां विषये प्रेरणार्थे णिच् प्रत्ययः इति तत्र विभाजनम् अस्ति। अयं सामान्यः नियमः। एवं सति कुत्रचित् अन्यगणस्य धातोः विषये अपि स्वार्थे णिच् प्रत्ययः कृतः दृश्यते। So for some verbs of 1st to 9th gana, a णिच् pratyaya is seen added, but the preranarthaka, prayojaka meaning is not there. The meaning is that of the original verb, but the णिच् pratyaya gets added. A typical example is pariveshayati. पूर्वस्मिन् वर्गे अस्माभिः दृष्टं विष इति धातुः अस्ति, सः वस्तुतः तृतीयगणस्य धातुः अस्ति। तस्य रूपाणि क्लिष्टानि सन्ति, दर्शयामि, परन्तु तत्र परिवेशयति इति यद् रूपम् अस्माभिः बहुवारं प्रयुज्यते, तत्र विषधातोः एव अर्थः, व्याप्तिः इति यः अर्थः पूर्वस्मिन् वर्गे मया विस्तरेण परिवेशयति इत्यस्य विषये स्पष्टीकरणं दत्तम्। अतः तत्र परिवेशयति इत्यत्र विषधातोः एव अर्थः, परन्तु तत्र णिच् प्रत्ययः कृतः अस्ति। एतादृशः णिच् प्रत्ययः स्वार्थे णिच् प्रत्ययः इति नाम्ना ज्ञायते। दशमगणस्य धातुभ्यः तु नित्यं स्वार्थे णिच् प्रत्ययः भवति। अन्यगणस्य ये धातवः तेषां विषये कुत्रचित् णिच् प्रत्ययः स्वार्थे कृतः दृश्यते। तस्य साधुत्वज्ञापनार्थं भर्तृहरिविरचिते वाक्यपदीये विद्यमानम् एकं वाक्यं सिद्धान्तरूपेण स्वीक्रियते। निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते। Let us talk a little bit about Vakyapadiyam for a minute. Bhartruhari, a great grammarian, अनेन व्याकरणशास्त्रस्य वाक्यपदीयम् इति कश्चन क्लिष्टः ग्रन्थः विरचितः. One of the extremely fine books on Sanskrit grammar. It is pretty advanced, even not taught at the level of MA, or only some portions of this book are taught at the level of MA. Only people who are really interested in learning deepest aspects of Sanskrit grammar, they go and learn Vakyapadiyam on their own. On the website, the entire Vakyapadiyam is there. Ayam granthaha shloka rupena virachitaha asti. It's verses one by one. तत्र कारक प्रकरणे विद्यमानः अयं श्लोकः न्यग्भावना न्यग्भवनं रुहौ शुद्धे प्रतीयते। न्यग्भावना न्यग्भवनं ण्यन्तेऽपि प्रतिपद्यते। अवस्थां पंचमीं प्राहुः ण्यन्ते तां कर्मकर्तरि। निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते। This is actually one of the very famous, well-studied, well-analyzed lines of Vakyapadiya. Equally complex. There are multiple layers of meaning presented in this particular set of verses. They get unfolded more and more you study this particular topic. Tat sarvam atra na avashyakam. Atra kevalam idam vakyam asya prarambhikastariyah arthaha. Only the initial level of meaning of this particular verse, not even the verse, this particular line is expected over here. So atra kimuchyate nivrutta preshanat dhatoho. Preshana means preranartha. Nivrutta means gone away, retired, no more in action. Ataha
यत्र णिच् प्रत्ययः प्रयुज्यते परन्तु प्रेषणम् इत्युक्ते प्रेरणा इति अर्थस्य निवृत्तिः भवति. The णिच् pratyaya in general will bring the preranartha along with it, but sometimes that preranartha somehow disappears. The णिच् pratyaya remains as it is, but the preranartha disappears. Such a णिच् pratyaya which is no more associated with the preranartha is called swarthe णिच्. Prakruta means swartha, original meaning. So nivritta preshanat dhatoho सह धातुः यस्मात् प्रेषणम् इत्युक्ते प्रेरणा इति अर्थः निवृत्तः. The meaning has been removed. Only the dhatu, simple dhatu now remains. णिच् प्रत्यय is also there, but meaning is not there. तत्र विद्यमानः णिच् प्रत्ययः स्वार्थे णिच् इति नाम्ना ज्ञायते. कुत्र कुत्र एतादृशः णिच् भवति इति तत्र अग्रे विवृतमस्ति. तस्य विषये इदानीं चिन्तनं नावश्यकम्. कः अर्थः सामान्यरूपेण तदेव ज्ञेयं. केषुचन प्रयोगेषु धातोः णिच् प्रत्ययः कृतः अस्ति, परन्तु तत्र प्रेरणार्थकता नैव विवक्षते. So when the णिच् pratyaya is added, it will bring the preranarthakata with it. But that preranarthakata somehow disappears. The णिच् will remain. So it's basically null and void णिच्. That णिच् is called prakrute arthe णिच् pratyaya or swarthe णिच् pratyaya. केषुचन प्रयोगेषु धातोः णिच् प्रत्ययः कृतः अस्ति, परन्तु तत्र प्रेरणार्थकता नैव विवक्षते, अपि तु धातोः मूलः अर्थः एव स्फुटीभवति. स्फुटीभवति इत्युक्ते स्पष्टीभवति. तादृशेषु स्थलेषु स्वार्थे णिच् प्रत्ययः अस्ति इति ज्ञेयम् इति अस्य वाक्यस्य आशयः. एतादृशं कुत्र पंडितैः कृतं दृश्यते. So we are not allowed to do like this. Take any random dhatu, add a णिच् and then get rid of प्रेरणार्थ. We don't do any of these things. We are not even allowed. परन्तु तत्र पंडितैः कुत्रचित् एतादृशं कृतम् अस्ति. कुत्र कृतम् अस्ति? सो प्रयोगसौलभ्यार्थं द्वितीयः गणः, तृतीयः गणः, सप्तमः गणः एतादृशानां धातूनां कृते तेषां क्लिष्टरूपाणि दृष्ट्वा. Everybody knows the forms of the verbs in the second, third, seventh gana are complex. So tatra क्लिष्टरूपाणि दृष्ट्वा एतादृशः स्वार्थे णिच् प्रत्ययः पंडितैः तत्र अनुमन्यते. यथा मया पूर्वम् उदाहरणं दत्तं, विष इति धातुः अस्ति, तस्य वस्तुतः तृतीयगणस्य धातुः अस्ति, अतः रूपाणि कथं भवन्ति? वेवेष्टि, वेविष्टः, वेविशति, वेवेक्षि, वेविष्ठः, वेविष्ठ, वेवेष्मि, वेविश्वः, वेविष्मः. एतेषां स्मरणं कष्टमेव. अतः अत्र पंडितैः स्वार्थे णिच् प्रत्ययः अनुमन्यते. They say that bring a णिच् without the preranartha and it becomes a swarthe णिच्, and once it becomes a swarthe णिच्, the forms will be like the 10th gana, which are obviously significantly easier. वेशयति, वेशयतः, वेशयन्ति, वेशयसि, वेशयथः, वेशयथ, वेशयामि, वेशयावः, वेशयामः. तत्र परि इति उपसर्गस्य उपस्थितौ प्रयोगः प्राधान्येन दृश्यते, अतः परिवेशयति, परिवेशयतः इत्यादीनि रूपाणि तत्र भवन्ति. एतादृशं स्वार्थे णिच् प्रत्ययस्य विधानं शिष्टप्रयोगं दृष्ट्वा एव करणीयं. सो ओन्ली वेयर योर टीचर्स, बुक्स, commentaries tell you, only where the shishtas are seen using words like this, तत्र एतादृशः प्रयोगः करणीयः. एकं साहित्ये विद्यमानम् उदाहरणं ददामि. देवी सप्तशत्याः प्रथमः श्लोकः. सावरणी सूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तरात् गदतो मम. सो सावरणीः सूर्यतनयो यो मनुः कथ्यते अष्टमः. द 8th मनु, सावरणी, तस्य उत्पत्तिं निशामय तदुत्पत्तिं, तस्य उत्पत्तिं,
how that eighth Manu was born. I am explaining this in details. Nishamaya. Reflect upon that. Perceive, understand, think about it. सो तत्र अस्मिन् वाक्ये निशामय इति प्रयोगः अस्ति. It's a simple lot lakara madhyama purusha ekvachana. The rishi is talking to the king that now I will tell you how the eighth Manu was generated, and you listen to it, you reflect upon what I am telling you right now. Tatra nishamaya iti prayogaha vastutah प्राकृते अर्थे णिच् प्रत्ययं कृत्वा सिद्ध्यति. कथमिति चेत् अत्र शम इति मूलः धातुः. शम आलोचने, टू परसीव, टू रिफ्लेक्ट अपॉन इति धातुः अस्ति. अयं धातुः दशमगणस्य एव धातुः. सो चुरादिः एव. सो टेक्निकली देयर इज ऑलरेडी अ स्वार्थे णिच्. बट द प्रॉब्लम इज इन द धातु पाठ चुरादिगणस्य अयं धातुः आत्मनेपदी अस्ति. आत्मनेपदित्वात् अस्य लोटलकारस्य रूपं निशामयस्सुव इति भवति. You have to follow the rules of the grammar. If it is atmanepadi verb, the form will be nishamayasva, like vandasva, labhasva, nishamayasva. अतः अत्र निशामयस्व इति रूपं स्यात्. अयं धातुः परस्मैपदी नास्ति. अतः निशामय इति रूपस्य साधुत्वं वक्तुं कष्टम्. व्याकरणदृष्ट्या रूपं किं? निशामयस्व. इष्यते किं? निशामय. तत्र कथं साधुत्वम् उच्यते इति चेत् तत्र आदौ स्वार्थे णिच् प्रत्ययः, तदनन्तरं प्रेरणार्थे णिच् प्रत्ययः. So we add two consecutive णिच् pratyayas. Adau swarthe णिच्. This swarthe णिच् is because it is in the 10th gana. We are not doing anything new. चुरादि गणस्य सर्वेभ्यः धातुभ्यः स्वार्थे णिच् प्रत्ययः भवति. अतः अत्र स्वार्थे णिच् क्रियते. तदनन्तरं we add a प्रेरणार्थक णिच् प्रत्यय. The final form is nishamaya. This preranarthaka णिच् pratyaya comes along with the preranartha, and then the preranartha gets lost, leaving behind simply the shell, leaving behind simply the णिच् pratyaya, which is justified by nivritta preshanat dhatoh prakruterthe णिजुच्यते. अतः अत्र किं क्रियते? स्वार्थे णिच् प्रत्ययः, तदनन्तरं प्रेरणार्थे णिच् प्रत्ययः. Once you have two different णिच् pratyayas, you get the ubhaya paditva. We will not go in the why, how and when. परंतु तत्र णिच् प्रत्ययः प्रेरणार्थे यदा क्रियते, वस्तुतः पूर्वस्मिन् वर्गे मया पाठितमासीत्. णिचश्च इति तत्र सूत्रमस्ति. प्रेरणार्थे णिच् प्रत्ययः यदा क्रियते तदा उभयपदित्वं भवति. अतः this स्वार्थे णिच्, it causes an atmanepada. But you add a preranarthe णिच्, it will cause an ubhayapada. So you will get the form called nishamaya. And technically, if this would have been preranarthe णिच्, nishamaya would be a different meaning. We want a normal meaning. This is simply listen to me or reflect upon. This is not make somebody reflect upon. Atra preranarthah nasti. Atah nishamaya ityatra केवलं स्वार्थे णिच् तदनन्तरं प्रेरणार्थे णिच् इति क्रियते चेत् अर्थे परिवर्तनं स्यात्. तत् तथा मा भूत्. अतः प्रेरणार्थे णिच् प्रत्ययं कृत्वा प्रेरणार्थकस्य लोपः, निवृत्तिः क्रियते. So this is basically tricks of the trade. We don't know whether Markandeya Rishi, when he spoke all this, whether such derivation was acceptable and so on. This is basically grammarians trying to juggle around to make themselves happy. So tatra प्रेरणार्थे णिच् प्रत्ययः क्रियते, प्रेरणार्थकस्य लोपः भवति. निशामय इत्यत्र स्वार्थे णिच् पुनरेकवारं स्वार्थे णिच् इति द्वयोः णिच् प्रत्ययोः प्रयोगेण रूपं सिद्ध्यति. एवमेव तर्ज इति धातोः तर्जयति इति रूपं, भर्त्स इति धातोः भर्त्सयति इति रूपं.
एतौ द्वौ अपि चुरादिगणस्य आत्मनेपदी धातु स्तः, अतः तत्र तर्जयते भर्त्सयते इति रूपं स्यात्। तर्हि तर्जयति भर्त्सयति इति रूपं कथं साधुत्वं प्राप्नोति इति चेत् तदेव उत्तरं स्वार्थे णिच् तदनन्तरं प्रेरणार्थे, प्रेरणार्थे और प्रेषणार्थे, दिस इज नॉट a typo, the original Vakyapadiyam verse says निवृत्त प्रेषणात् धातुः, so I am using the word प्रेषणार्थे in the discussion, द्वयोः अर्थः समानः। so अत्र स्वार्थेणि च ततः प्रेरणार्थे और प्रेषणार्थेणि च तदनन्तरं प्रेरणार्थकस्य निवृत्तिः, अनेन प्रकारेण एतौ द्वौ प्रयोगौ तर्जयति भर्त्सयति इति अपि भवतः। अन्यः एकः साहित्यप्रयोगः अत्र अस्मिन् सन्दर्भे अस्माभिः द्रष्टव्यः। तत्र रघुवंशे अन्तिमे सर्गे प्रार्थयन्त शयनोत्थितं प्रियाः तं निशात्य विसर्गचुम्बनम् इति निर्देशः लभ्यते। In this particular line, there is this word called प्रार्थयन्त। अस्य पदपरिचयः कः? प्रार्थयन्त इति प्रयोगः प्र उपसर्गपूर्वकस्य अर्थ इति धातोः लङ् लकारस्य प्रथमपुरुषबहुवचनरूपम् अस्ति। The prathama purusha bahuvachana of the lang lakara in the atmanepada, for example, avandata, avandetam, avandanta. In the same way, for the artha dhatu, it will be arthayata, arthayetam, arthayanta, and then you have a pra upasarga. So pra plus arthayanta becomes prarthayanta. अत्र अर्थ इति चुरादिगणस्य धातुः अस्ति, सः मूलरूपेण आत्मनेपदी एव, अतः प्रार्थयन्त इत्यत्र प्रयोगे कोऽपि दोषः नास्ति। So technically this current discussion of the णिच् प्रत्यय is nowhere in the picture. The line is clear, there is no grammatical error. प्रार्थयन्त शयनोत्थितं प्रियाः इति प्रयोगः अवश्यं साधु अस्ति, तत्र कोऽपि दोषः न भवेत्। परन्तु कुत्रचित् some manuscripts have some errors and that gets propagated and so on. प्रार्थयन्ति शयनोत्थितं प्रियाः इति पाठः दृश्यते. There is a different version, most likely erroneous version, but this is prevalent, and that version says प्रार्थयन्ति. सिद्धांत कौमुदीकारेण अपि प्रार्थयन्ति इत्यस्यैव पाठस्य निर्देशः कृतः अस्ति. So probably the copy of Raghuvamsha that he had this form प्रार्थयन्ति. So अत्र प्रार्थयन्ति इति लट् लकारस्य प्रयोगः यदि स्वीक्रियते तर्हि तत्र साधुत्वं कथं वक्तव्यम्? किमर्थमिति चेत् अर्थ इति धातुः आत्मनेपदी अस्ति, अतः प्रार्थयन्ते इति प्रयोगः भवेत्, नाट् प्रार्थयन्ति। अतः अत्र यदि प्रार्थयन्ति इति लट् लकारस्य प्रयोगः अत्र स्वीक्रियते तर्हि तत्र अस्य पाठस्य समर्थनं कर्तुं पुनरेकवारं निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिच् प्रयुज्यते इति सिद्धान्तः उपयुज्यते। प्र उपसर्गः अर्थधातुः तत्र स्वार्थे णिच् अत्र आत्मनेपदमस्ति, पुनरेकवारं प्रेरणार्थे णिच् तत्र उभयपदित्वं सिद्ध्यति। सो प्रेरणार्थे णिच् प्रत्यय विल ब्रिंग उभयपद, सो तत्र उभयपदं सिद्ध्यति। अत्र प्रेरणार्थे णिच् प्रत्यये कृते निवृत्त प्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते इति सिद्धान्तेन णिच् प्रत्ययस्य प्रेषणम् इति अर्थस्य निवृत्तिः भवति। अतः तत्र द्वितीयः स्वार्थे णिच् इत्येव वक्तुं शक्यते। एतादृशं कृत्वा प्रार्थी इति उभयपदी धातुः तस्य लट् लकारस्य प्रथमपुरुष बहुवचनं प्रार्थयन्ति इति भवति। अनेन प्रकारेण मूलपाठे तु दोषः नास्ति, परन्तु पाठभेदः प्रार्थयन्ति इति यदि स्वीक्रियते तर्हि तत्र तस्य समर्थनं निवृत्तप्रेषणात् धातोः प्राकृतेऽर्थे णिजुच्यते इति सिद्धान्तेन कृतम् अस्ति। अनेन प्रकारेण अत्र एतयोः पाठयोः मिलित्वा णिच् प्रत्ययः स्वार्थे कथं भवति, कुत्र प्रयुज्यते, तत्र निवृत्तप्रेषणात् धातोः इति वाक्यपदीयस्य
वाक्यस्य कः अर्थः, तस्य कानि उदाहरणानि इति सर्वं विस्तरेण चर्चितम् अस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 55तमः 56तमः च पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 57तमः पाठः क्त्वा इति प्रत्ययस्य विषये किञ्चित् पाठयति। क्त्वा इति प्रत्ययः सर्वैः ज्ञायते एव। पठित्वा, लिखित्वा, हसित्वा, गत्वा, नत्वा, श्रुत्वा, कृत्वा बहूनि रूपाणि अस्माभिः प्रतिदिनं प्रयुज्यन्ते। तत्र क्त्वा प्रत्ययस्य प्रयोगे एकः विशेषः नियमः पाणिनिना उक्तः अस्ति। So we happen to follow that rule unknowingly, without even knowing that such a rule exists. But when we open our eyes and look at the books of grammar, we see that particular rule, and then we reflect upon, are we actually following that rule while using the ktva pratyaya? So tatra ktva pratyasya विषये कः नियमः उच्यते? यत्र द्वयोः क्रिययोः कर्ता समानः अस्ति, तत्र पूर्वकालिकक्रियां दर्शयितुं क्त्वा प्रत्ययः प्रयुज्यते। समानकर्तृकयोः पूर्वकाले इति सूत्रम्। कः अर्थः? इमेजिन् रामः आदौ पठति, तदनन्तरं गच्छति। तत्र क्रियाद्वयमस्ति, पठनक्रिया एंड गमनक्रिया। तत्र पूर्वकालिका क्रिया, प्रारंभे विद्यमाना क्रिया पठनक्रिया। अतः तत्र क्त्वा प्रत्ययस्य योजनेन रामः पठित्वा गच्छति इति प्रयोगः संभवति। The important point that we usually take granted or that we usually overlook is that these two actions, patha and gama, तत्र द्वयोः क्रिययोः कर्ता समानः एव भवेत्। रामः एव पठति, तदनन्तरं रामः एव गच्छति। Same person performs the first kriya and then the second kriya, तत्र एव क्त्वा प्रत्ययः प्रयुज्यते। रामः आदौ खादति, तदनन्तरं रामः एव पठति। तत्र खादति इति पूर्वकालिकक्रिया, पठति इति उत्तरकालिकक्रिया, तयोः कर्ता समानः, अतः खादित्वा पठति इति प्रयोगः भवति। यदि द्वौ कर्तारौ भिन्नौ स्तः, कृष्णः आदौ पठति, ततः रामः गच्छति, so two actions are there, pathana kriya is there and gamana kriya is there. Pathana kriya happens earlier, gamana kriya happens later, but pathana kriya is done by Krishna, gamana kriya is done by Rama. अस्यां स्थितौ कृष्णः पठित्वा रामः गच्छति इति प्रयोगः न क्रियते. So I am sure you don't do this prayoga, but probably we did not know the real reasoning behind it. So tatra ayam niyamah asti. Next time onwards, when you use tva pratyay in your sentence, reflect upon whether you are actually following this dvayoho kriyayoho karta samanaha part. So Krishnah adau pathati tatah ramah gacchati इत्यत्र कृष्णः पठित्वा रामः गच्छति इति अनुचितम् अस्ति। तत्र द्वयोः क्रिययोः कर्तारौ समानौ न स्तः इति सामान्यः नियमः। द्वयोः क्रिययोः कर्ता समानः अस्ति चेदेव पूर्वकालिकक्रियां दर्शयितुं क्त्वा प्रत्ययः प्रयुज्यते। परन्तु साहित्ये कुत्रचित्, not always, परन्तु केषुचन स्थलेषु क्त्वा प्रत्ययस्य प्रयोगः भिन्नकर्तृकत्वस्य विषये अपि कृतः दृश्यते। In some rare cases, you see two different actions, first action done earlier and then the second action. The ktva pratyaya is actually used on the first action, but if you analyze, you will realize that first action is done by a different person, second action is done by something else. So tatra कुत्रचित् साहित्ये भिन्नकर्तृकत्वे सति अपि क्त्वा प्रत्ययः कृतः दृश्यते,
एतादृशेषु स्थलेषु स्थितस्य इति पदस्य अध्याहारं कृत्वा समानकर्तृकत्वं स्वीक्रियते. So in order to fit in the rules of grammar, somehow samana kartrukatvam must be acceptable. Unless there is the samana kartrukatvam, ktva pratyaya cannot be used. Samana kartrukatvam yadi udahaरणेषु न दृश्यते तर्हि तत्र कथञ्चित् somehow स्थितस्य इति शब्दस्य अध्याहारं कृत्वा समानकर्तृकत्वं स्वीक्रियते. Some examples, some of them are well known, some are not that known. Drishtveva swajanam krishnam, and then sidanti mama gatrani mukham cha parishushati. So atra drishtva iti ktva pratyayantah shabdah tatra kriyadvayam kim asti. So when a ktva pratyay is used, you will have two kriyas. So what are the two kriyas? दृष्ट्वा दर्शन क्रिया इति प्रथमा क्रिया, सीदन्ति इति द्वितीया क्रिया. First Arjuna sees his own people, then the gatras, the organs start shivering. अतः अत्र दर्शन क्रिया अर्जुनेन कृता, सदन क्रिया, सद इति मूलः धातुः, तस्य लट् लकारे सीदन्ति सीदति इति रूपं भवति, परन्तु ल्युट् प्रत्यय तु सदन इत्येव. सो सदन क्रिया गात्रैः कृता अस्ति. सीदन्ति मम गात्राणि. अतः तत्र दर्शन क्रिया सदन क्रिया इत्येतयोः कर्तारौ भिन्नौ स्तः. अस्मिन् स्थले क्त्वा प्रत्ययः वस्तुतः न भवेत्, तथापि अयं प्रत्ययः अत्र प्रयुक्तः दृश्यते. अतः कथञ्चित् somehow समानकर्तृत्वं तत्र स्थापनीयम्. We must force the समानकर्तृत्व over there. कथं तत् क्रियते इति चेत् स्थितस्य इति शब्दः तत्र संस्थाप्यते. दृष्ट्वेव स्वजनं कृष्णं स्थितस्य मम गात्राणि सीदन्ति. What magic does this do? As soon as you bring the word sthitasya, the two actions are no more drushtva and sidanti, but the two actions connected by the ktva pratyaya are drushtva and sthita. Swajanam drushtva sthitasya mama gatrani sidanti. So aham swajanam drushtva sthitah asmi mama gatrani sidanti. Now there is a darshana kriya and there is a sthana kriya. Dvayoho kartaro Arjuna. So Arjuna sees and Arjuna is standing. So what a beautiful solution over here. Swajanam drushtva स्थितस्येति अध्याहारः क्रियते चेत्, स्वजनं दृष्ट्वा स्थितस्येति अध्याहारः क्रियते चेत् तत्र समानकर्तृत्वम् अपि सिद्ध्यति. अतः स्वजनं दृष्ट्वा स्थितस्य मम गात्राणि सीदन्ति इत्यत्र दर्शनक्रिया तथा च स्थानक्रिया एतयोः समानकर्तृकत्वम् अस्ति. रघुवंशे अयं प्रयोगः प्रथमे सर्गे मत्प्रसूतिम् अनाराध्य तव सन्ततिः प्रजा न भविष्यति. So technically speaking, anaradhya, the aradhana is being or not being done by the king. Bhavishyati is associated with praja. अतः तत्र भिन्न कर्तृकत्वम् अस्ति. तथापि अनाराध्य इत्यत्र क्त्वा प्रत्ययः इत्युक्ते ल्यप् प्रत्ययः प्रयुक्तः अस्ति. तत्र स्थितस्य इत्यस्य अध्याहारः. मत् प्रसूतिम् अनाराध्य स्थितस्य. You who are standing in the sense staying like that, without doing the pujana of my prasuti, kamadhenoho putri nandini, tava prajana bhavishyati. Once sthitasya is brought in the picture, idanim anaradhanam tatha cha sthanam dvayoho api karta raja samanaha eva. मया आगत्य दशदिनानि अतीतानि इति नाटकेषु प्रयोगः दृश्यते. मया आगत्य दशदिनानि अतीतानि. अत्रापि आगत्य इत्यस्य कर्ता अहम् इति, अतीत इत्यस्य कर्ता दिनम् इति भिन्नकर्तृकत्वम् अस्ति. तथापि ल्यप् प्रत्ययः. कथं तस्य समर्थनमिति चेत् आगत्य स्थितस्य मम दशदिनानि अतीतानि.
I came and I am staying for 10 days. आगत्य स्थितस्य मम 10 दिनानि अतीतानि. केशेषु केशेषु गृहीत्वा इदं युद्धं प्रवृत्तम्. Kesha Keshi is a word in Sanskrit when two people fight by pulling each other's hairs. Kesha Keshi is the name of that fight. So Kesheshu Kesheshu Gruhitva, pull each other's hairs. Kesheshu Kesheshu Gruhitva idam yuddham pravrittam. Tatra Gruha ityasya karta, the person who is holding the hairs. Pravrittam ityasya karta tu yuddham. So युद्धं प्रवृत्तं कर्तरिक्त प्रत्ययः अस्ति. अतः अत्रापि भिन्नकर्तृकत्वम् अस्ति. तस्य समाधानं कथं? स्थित इति शब्दस्य प्रयोगः. केशेषु केशेषु गृहीत्वा स्थितयोः, two people who are standing by holding each other's hairs, तत्र युद्धं प्रवृत्तम्. अतः very beautiful technique actually. स्थितस्य और स्थितयोः, स्थितानां, whichever vibhakti is appropriate, तस्य शब्दस्य अध्याहारं कृत्वा अत्र समानकर्तृकत्वम् अवश्यं दर्शयितुं शक्यते. तादृशं समानकर्तृकत्वं क्त्वा प्रत्ययस्य प्रयोगे आवश्यकम् अस्ति. अयं सर्वः विषयः अत्र अस्मिन् पाठे चर्चितः वर्तते. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 57तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 58तमः पाठः गृ इति धातोः रूपाणि कानि सन्ति तद् विवृणोति. So the lesson is actually very simple, a good place to score in the exam. गृ निगरणे, to swallow, इति तुदादिगणस्य षष्ठगणस्य धातुः परस्मैपदी धातुः सेट् अस्ति. अस्य धातोः रूपाणि अत्र अस्मिन् पाठे उक्तानि सन्ति. लट् लकारस्य रूपे गृ इत्यस्य गिर् इति परिवर्तनं, तदनन्तरं तत्र रेफस्य विकल्पेन ल इति आदेशः भवति. So the reason why this verb is taught in this lesson is because this special transformation happens. The r gets somehow transformed into l. The sutra over there is achi vibhasha. So gru ityatra adau ikarah agacchati. The first step is e. Ru becomes e. So that is sutram ruta it dhatoho. Only the names of the sutras are required. The meanings of the sutras are not required. Ruta it dhatoho iti sutrena gru ityasya gir iti parivartanam. Tadanantaram गिर इत्यस्य गिर और गिल इति परिवर्तनम् अचि विभाषा इति सूत्रेण. अतः गृ इत्यस्य गिरति नो चेत् गिलति इति रूपं भवति. अनेनैव प्रकारेण लोट् लकारे गिरतु गिलतु, लङ् लकारे अगिरत् अगिलत्, विधिलिङ् लकारे गिरेत् and गिलेत्. Only these, we don't need to go in the other complex lakaras. Etesham chaturnaam lakaranam rupam manasi samyak rupena sansthapaniyam. And all the other forms will be like that. So girati girataha giranti. Similarly, gilati gilataha gilanti. Or say agirat agiratam agiran, agilat agilatam agilan. Aneneva prakarena tatra rupani bhavanti. Krudanta rupeshu गृ इत्यस्य गर इति परिवर्तनं भवति, गिर इति न भवति. तदनन्तरं पुनरेकवारं विकल्पेन लत्वं, सेम सूत्रम अचि विभाषा गर और गल इति परिवर्तनं भवति. यदि तत्र इडागमः भवति तर्हि इडागमस्य विकल्पेन दीर्घादेशः भवति. वृतो वा इति सूत्रमस्ति. अतः तुमुन् इति प्रत्ययः, पठितुं लेखितुं हसितुं, that तुमुन् प्रत्यय तस्य चत्वारि रूपाणि सम्भवन्ति. First, you have the option of r versus l, and then you have the option of doing the dirgha on that ikara. So garitum or garitum, galitum or galitum.
4 options. Why? Because you have choices at 2 levels. Gara versus Gala, and for each of them, Hraswa Ikara versus Dirgha Ikara. So Garitum Garitum, Galitum Galitum. Same for Tavya Pratyaya. Garitavya Garitavya, Galitavya Galitavya. लृट् लकारस्य विषये अपि तथैव. गरिष्यति गरीष्यति, गलिष्यति गलीष्यति. एतत् सर्वं स्मरणे स्थापनीयम्. अनियर्, अनियर् प्रत्ययस्य विषये इडागमः नास्ति. पठनीय, हसनीय, लेखनीय. So this idagama part does not come in, but gara versus gala is always there. So garaniya galaniya iti रूपद्वयम्. अत्र रूपे garaniya iti nasti, because there is a repha, na has been converted to na. So this could be a trick question. Garaniya, garaniya, galaniya, which is the right form? The right form is garaniya and the right form is galaniya, not galaniya or not garaniya. Ante kanichana vishishta krudanta rupani. So a different set of krudanta forms which have additional complex rules which are not needed. Only the forms need to be learned. Ktva pratyanta rupam asti girtva. Just like the way tru becomes tirtva, in the same way gru becomes girtva. Lip pratyanta form pragirya. Kta pratyanta form girna. These are actually very similar to tru. So if you know tru form, tirtva, avatirya, avatirna, and tirnavat. Same way gru also. Girtva, pragirya, girna, girnavat. एतानि सर्वाणि एव रूपाणि अत्र अस्मिन् पाठे उक्तानि वर्तन्ते. अयमेव अत्र अस्य पाठस्य विषयः. गृ धातोः भिन्नानां रूपाणाम् अत्र संकलनं कृतमस्ति. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 58तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 59तमः पाठः केषाञ्चन धातूनां क्त प्रत्ययान्त रूपाणां परिगणनं करोति. So we have a bunch of dhatus, some 8 to 9 dhatus, and the kta pratyanta forms have been discussed. All must be memorized. So dha iti dhatuhu, dadhati iti tatra rupam bhavati. Tasya kta pratyanta rupam hit iti bhavati, not dhat, hit. Similarly, ktavatu pratyay will be hitavat. Abhihitam, nihitam इत्येतेषु उदाहरणेषु इत्येतेषु रूपेषु अयं हित इति शब्दः दृश्यते. दधातेः हिः इति सूत्रेण धा इति धातोः हि आदेशः भवति. So it is not dhat or dhait or anything, hit or hitavat. नुद प्रेरणे टू इंस्पायर इत्यस्य लट् लकारे नुदति इति रूपमस्ति. क्त प्रत्ययान्त रूपम नुन्न or nutta. So there is an optional nakaradesha for both. So the two takaras nutta or both the takaras get converted to nakara nunna. Similarly, nunnavat, nuttavat. Ktavatu pratyanta forms are easy. Once you get the kta, just add the vata or vana and that becomes the ktavatu pratyanta form. Understand this. This hitavata is the pratipadikam. The napumsaka form will still be hitavata. Pullinga will be hitavan. The strilinga will be hitavati. Aneneva prakarena nunnavat, nunnavan, nunnavati. Nuttavat, nuttavan, nuttavati. Agre api tadrishameva ज्ञेयम्. गृ इति धातुः गिलति और गिरति उभयथा लट् लकारे. इदानीमेव दृष्टं. गीर्ण नो चेत् गीर्णवत् इति रूपम्. पच इति धातुः पचति और पच्यते इति लट् लकारे. पक्व इति रूपमस्ति. नॉट पचित, नॉट पक्त, नॉट एनीथिंग एल्स. पक्व इति रूपमस्ति. पक्ववत् इति क्तवतु प्रत्ययान्त रूपम्. तत्र पचो वहा
इति प्रत्ययतकारस्य वकारादेशः भवति। पचो वः। प्र उपसर्गपूर्वकः यत इति धातुः प्रयतते इति लट्लकारस्य रूपं प्रयत्त और प्रयत्तवत्, नॉट प्रयतित। जागृ टू स्टे अवेक और टू वेक अप इत्यस्मिन् अर्थे अयं धातुः प्रयुज्यते। अदादिगणस्य धातुः, द लट् लकार फॉर्म्स आर इंपॉर्टेंट। जागर्ति, जागृतः, जाग्रति। या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः। सो जागर्ति एंड जाग्रति अस्य क्त प्रत्ययन्त रूपम, नॉट जागृत, नॉट जागृत, नॉट जागरत, जागरित एंड जागरितवत्। खन टू डिग इति खनति इति रूपम, द क्त प्रत्ययन्त फॉर्म, not khanit or khant, it is khat, not even khat. So nama becomes nat, gama becomes gat, khana becomes hat, but khana becomes khat or khatavat. Ante swap iti dhatuhu, to sleep, swapiti, swapitaha, swapanti, not swapinti. स्वपिति स्वपितः स्वपन्ति इति रूपाणि तत्र सुप्त, नॉट स्वप्त और नॉट स्वपित, सुप्त और सुप्तवत् इति क्त प्रत्ययन्त रूपम्। अनेन प्रकारेण एतेषां सर्वेषां धातूनां लट् लकारस्य रूपम् अपि स्मरणे स्थापनीयम्, क्त प्रत्ययन्त रूपम् अपि स्मरणे स्थापनीयम्. So the exam can have questions in various manners. There might be match the pairs, lat lakara form in one case and kta pratyanta form in other column, or they will give a lat lakara form and they will ask the corresponding kta pratyanta or ktavatu pratyanta form, and so on. They might give certain options and ask you to find out which of these are correct kta pratyanta forms and which are wrong kta pratyanta forms. अनेन प्रकारेण अस्य पाठस्य अयमेव विषयः, केषाञ्चन धातूनां क्त प्रत्ययन्त रूपाणि अत्र पाठितानि वर्तन्ते। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 49तमः पाठः समाप्तः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 6तमः पाठः स्वप्त तथा स्वपित इति द्वयोः शब्दयोः विषये किञ्चित् प्रतिपादयति। तत्र स्वप टू स्लीप इति धातोः लोट लकारस्य रूपाणि अत्र निर्दिष्टानि वर्तन्ते। स्वपितु और स्वपितात्, स्वपितां स्वपन्तु, स्वपिः और स्वपितात्, स्वपितं स्वपित, स्वपानि स्वपाव स्वपाम. You are welcome to memorize these forms, but that particular thing verbatim is not needed for the exam. So here in this table, this madhyama purusha bahuvachana form swapita is of our interest. स्वपित इति स्वपधातोः लोट लकारे मध्यम पुरुषस्य बहुवचनम्. So you all sleep, यूयं स्वपित इति प्रयोगः. रूपसिद्धौ तत्र इडागमः भवति. सो स्वप इति धातुः तत्र इडागमः भवति ऋतादिभ्यः सार्वधातुके इति सूत्रम्. वैदिक रूपाणां सिद्धौ कथंचित् तत्र इडागमः न भवति. पूर्वमपि मया उक्तं वैदिक संस्कृतस्य भिन्नाः नियमाः सन्ति, लौकिक संस्कृतस्य भिन्नाः नियमाः सन्ति. अतः वैदिक रूपस्य सिद्धौ बहुलं छन्दसि इत्यनेन इडागमः न भवति. अतः वैदिक संस्कृते स्वप्त इति रूपमपि दृश्यते. This is actually more commonly known than swapita. So uttishthat ma swapta is a well-known phrase from Prashnopanishad. So people tend to read this phrase uttishthat ma swapta and then they tend to use the form swapta in their own language, which is not acceptable. That is the gist of this lesson. स्वप्त इति प्रयोगः स्वपित इत्यस्मिन् अर्थे केवलं वेदे भवति. लौकिक संस्कृते तु स्वपित इत्येव प्रयोगः भवेत्.
अतः लौकिकसंस्कृते अस्माभिः प्रयोगः करणीयः चेत् उत्तिष्ठत मा स्वपित इति भवति। तत्र मा इति अस्ति, पूर्वं मया पाठितं, माङ् इत्यस्य योगे लुङ्लकारः भवितुम् अर्हति। अतः लुङ्लकारस्य प्रयोगः करणीयः चेत् उत्तिष्ठत मा स्वाप्त इति वक्तव्यम्। So if you take this as a simple ma avyaya without nakara, then you can use lot lakara. But if you take this as mang avyaya, then you must use the lung lakara. This has been taught earlier in Bhasha Paka 1. अतः तत्र उत्तिष्ठत मा स्वाप्त इति वक्तव्यम्। लुङ् लकारस्य मध्यमपुरुष बहुवचनस्य रूपे अकारः अस्ति, अस्वाप्त इति दृश्यते, परन्तु माङ् अव्ययस्य योगे तत्र अकारस्य निषेधः भवति, अतः मा स्वाप्त इति प्रयोगः तत्र साधुत्वं प्राप्नोति। In the same way, जागृ इति धातोः अपि लोट् लकारस्य मध्यमपुरुष बहुवचनं जागृत इति अस्ति। अत्रापि यूयं जागृत इति प्रयोगः करणीयः। वेदेषु तु उत्तिष्ठत जाग्रत प्राप्यवरान् निबोधत इति दृश्यते। So that is a popular Vedic phrase. तद्दृष्ट्वा जाग्रत इति प्रयोगः कैश्चन जनैः क्रियते, तादृशः प्रयोगः लौकिकसंस्कृते नानुमन्यते। अतः तत्र तस्य स्थले जागृत इति प्रयोगः भवति। Earlier there was the mang avyaya, so we had discussion of lung lakara and so on. That is not needed over here. अतः अत्र लौकिकसंस्कृते उत्तिष्ठत जागृत इति प्रयोगः करणीयः, अयमेव अत्र आशयः। अनेन प्रकारेण अत्र अस्मिन् पाठे स्वप धातुः तथा च जागृ धातुः एतयोः स्वपित तथा जागृत इति साधुप्रयोगौ स्तः इति स्पष्टीकृतमस्ति। अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः षष्टितमः पाठः समाप्तः। अत्रैव अस्माकं प्रकरणस्य आवल्यां विद्यमानम् उपान्त्यं प्रकरणं क्रियापदविचारः इति अपि समाप्तम्।